व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समीपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। सम्प्रतं स्वरूपाणामेकशेष एकविभक्तौ इति विषये इति सूत्रविषये विचारः प्रचलति। पूर्वदिने विचारः सञ्जातः यत् एतस्य सूत्रस्य किमपि प्रयोजनं वर्तते न वा। तत्र भाष्यकारः समाहितवान् यत् अनेकार्थाविधाने अनेक शब्दत्वं प्राप्नोति इष्यते च एकेनापि अनेकस्य विधानं स्यात् तच्च यत्नं विना न भवितुमर्हति इति कृत्वा एकशेषः आरभ्यते इति समाधानं भगवता भाष्यकारेण दत्तम्। एवं अर्थम् इदम् उच्यते। अत्र भाष्यकारः पृच्छति भवतु नाम यत् प्रयोजनं प्रदर्शितं वर्तते तत् प्रयोजनं वस्तुतः आवश्यकं न वा। अस्ति प्रयोजनमेतत् इत्यरूपेण तत्र प्रश्नः। तस्य उत्तरं भवति किं तर्हि इति। अर्थात् अवश्यमेव तस्य प्रयोजनं तादृशं यथा कथितं तद् वर्तत एव। अत्र पुनः प्रश्नः भवति किमिदं प्रत्यर्थं शब्दाः अविनिविशन्ते इत्येवं दृष्टान्तम् आस्थाय स्वरूपाणाम् एकशेषः आरभ्यते न पुनः अप्रत्यर्थं शब्दः अविनिविशन्त इत्येवं दृष्टान्तम् आस्थाय विरूपाणाम् अनेकशेषः आरभ्यते। तात्पर्यम् इदमस्ति यादृशः पक्षः स्वीक्रियते तादृशः अपरपक्षोऽपि स्वीकरणीयः। पक्षः कः वर्तते? स्वरूपाणाम् अनेकेषां प्राप्तौ एकः शिष्यते अन्यो लुप्यते। एतस्य प्रतिपक्षः कः भवति? विरूपाणां प्राप्तौ तत्र अनेके शेषाः भवन्ति न कश्चन लुप्यते। एवं रूपेण तत्र प्रतिपक्षः भवितुमर्हति। अत्र स्वरूपाणाम् अनेकेषां प्राप्तिः किमर्थं भवति? प्रत्यर्थं शब्दाः अविनिविशन्ते। अर्थात् प्रत्येकम् अर्थं बोधयितुं तस्य अर्थस्य बोधनाय तत्तत् शब्दः प्रयुज्यते इत्यर्थः। यदा तत्र द्वौ रामौ भवतः परशुरामः रामश्च तयोः बोधनाय तत्र द्वौ राम शब्दौ प्रयुक्तव्यौ भवतः। एवमेव यदा त्रयः रामाः भवेयुः यथा तत्र परशुरामः दाशरथिः रामः बलरामः ततः एतेषां त्रयाणां बोधनाय त्रयाणाम् अर्थानां परिज्ञानाय त्रयाणां राम शब्दानां प्रयोगस्य सम्प्राप्तिर्भवति। एवं रीत्या प्रत्यर्थं
शब्दाः विनिवेशन्ते इत्यस्य तात्पर्यमादाय। तथैव तत्र इदृष्टान्तमास्थाय स्वरूपाणाम् एवं भूतानां राम प्रयुक्तानां ऋणशब्दानां तत्र एकशेषः भवति। एकः एव अवशिष्टः रामशब्दः, शिष्टः रामशब्दः सर्वान् रामान् बोधयति। एवमेव प्रतिपक्षविषये अप्रत्यर्थं शब्दाः विनिविशन्ति, अर्थात् एकस्य अर्थस्य परिबोधनाय भिन्ना भिन्नाः विरूपाः शब्दाः कथ्यन्ते। अप्रत्यर्थं शब्दाः विनिविशन्ते, अर्थात् एकस्यैव अर्थस्य सम्प्राप्तये अनेके शब्दाः यत्र न प्राप्ताः भवन्ति, तत्र अप्रत्यर्थं शब्दाः अविनिविशन्ति इत्यस्य तात्पर्यम्। एवं दृष्टान्तमादाय अयमपि पक्षः स्वीकरणीयः भवति यत्र विरूपाणां प्रयोगः वर्तते, विविधार्थबोधनाय विरूपाः शब्दाः प्रयुज्यन्ते, तत्र अनेकेषां शेषत्वं भवति, अर्थात् सर्वे तत्र शिष्टाः भवन्ति। तादृशः अपि कश्चन नियमविशेषः आरब्धव्यः इति प्रश्नः। एतस्मिन् विषये तत्र भाष्यकारस्य समाधानं वर्तते, तत्रैतत् स्यात् लघीयसी स्वरूपनिवृत्ति गरीयसी विरूप प्रतिपत्ति। तात्पर्यं किमस्ति? लाघवेन शब्दबोधनाय व्याकरणस्य मुख्यं प्रयोजनं। तत्र महाभाष्ये पूर्वमेव प्रतिपादितं, तत्र रक्षोहागमलघ्वसन्देहाः प्रयोजनम्। अत्र लघ्वर्थम् अध्येयं व्याकरणम् इत्युक्तं वर्तते। अत्र लाघवं किमस्ति? कुत्र वा वर्तते? स्वरूपाणां निवृत्तौ, तत्र स्वरूपनिवृत्तौ लाघवम्, अथवा विपरीत विरूप प्रतिपत्तौ लाघवम्। कुत्र लाघवं वर्तते? सामान्येन अनेकेषां शब्दानां सम्प्राप्तौ एकस्य शेषः भवति, अन्येषां लोपः भवति। तेन एकं विहाय अन्येषां स्वरूपाणां यन्निवृत्तिर्भवति तत्रैव लाघवं वर्तते। विरूपप्रतिपत्तौ तत्र गौरवं वर्तते। अतः भाष्यकारः कथयति, लघीयसी स्वरूपनिवृत्तिः गरीयसी विरूप प्रतिपत्तिः। एतस्मिन् विषये अन्योपि पक्षः भवितुम् अर्हति। तत् उच्यते, तच्च न लघीयसी विरूप प्रतिपत्तिः। किं कारणं? यत्र हि बहूनां स्वरूपाणाम् एकः शिष्यते, तत्र अवरतः द्वयोः स्वरूपयोः निवृत्तिः वक्तव्या स्यात्। अर्थात् स्वरूपनिवृत्तौ किं भवति, विरूपप्रतिपत्तौ किं भवति? स्वरूपनिवृत्तौ तत्र कार्यद्वयं क्रियते। एकः शेषः भवति, अन्येषां निवृत्तिः क्रियते। यथा बहूनां स्वरूपाणां तत्र एक शेषः क्रियते, तत्र एकः शेषः भवति, अवरतः द्वयोः स्वरूपयोः निवृत्तिर्भवति। तो प्रवृत्तिनिवृत्तयोः उभयोः ग्रहणात् अत्र किं भवति? तत्र गौरवम् आयाति। किन्तु यदा विरूपप्रतिपत्तिः क्रियते, तो केवलं प्रतिपत्तिरेव भवति, निवृत्तिर्न भवति कृत्वा तत्र लाघवं वर्तते। अतः उच्यते लघीयसी विरूपप्रतिपत्तिः गरीयसी तत्र
तत्र गरीयसी स्वरूप निवृत्तिः एव रूपेण एतत् समाधानं भगवता भाष्यकारेण तत्र अन्यस्मिन् पक्षे विहितम्। एतस्य समाधानमपि विचारयति भाष्यकारः। एवमपि एतस्मिन् सति किञ्चित् आचार्यः सुकरतरकं च एकशेषारम्भं मन्यते। किं तात्पर्यम् एतस्य? अत्र एकः पक्षः लघीयसी स्वरूप निवृत्ति, गरीयसी विरूप प्रतिपत्ति। एकः पक्षः लघीयसी विरूप प्रतिपत्ति, लघीयसी विरूप प्रतिपत्ति, गरीयसी स्वरूप निवृत्ति इति पक्षद्वयम्। अनयोः पक्षयोः कः पक्षः ज्ञायान् इति विषये भाष्यकारः समाददाति। एवमपि एतस्मिन् सति किञ्चित् आचार्यः सुकरतर्कम् इत्यस्य किं तात्पर्यं भवति? सुकरतर्कम् अत्र सुकरतरम् इति एव तत्र कन् प्रत्ययः भवति स्वार्थिकः। सुकरतरम् अर्थात् अत्यन्त सुलभम्। एतस्य व्याख्यानं कैटः विदधाति। एवं हि प्रकरणम् अभिन्न रूपं भवति वृद्ध्यो यूना इत्यादिभिः सूत्रैः एकशेषस्य विधानात् अनेक शेषारंभे तु हि पृथक् प्रस्थानतया गौरवं स्यात्। अत्र भाष्यकारः किं करोति? यत् अतीव सरलपद्धत्या विधानम् आवश्यकं भवति तदेव विदधाति। किञ्चात्र विद्यते अत्र एकशेषप्रकरणमस्ति। एकशेषप्रकरणमध्ये भाष्यकारः सूत्रकारः स्वरूपाणाम् एकशेष एक विभक्तौ वृद्ध्यो यूना तलक्षणश्चेदेव विशेषः स्त्री पुंवच्च पुमानि स्त्रिया भ्रातृपुत्रौ स्वश्रुतृभ्याम् एवं भूतानि अनेकानि सूत्राणि रचितानि एकशेष विधायकानि। तत्र भाष्यकारः तत्र स्वरूप निवृत्तौ एव तत्र लाघवं स्वीक्रियते। अतएव एतानि अनेकानि सूत्राणि विहितानि सन्ति, उपदिष्टानि सन्ति भगवता पाणिनिना एकशेष बोधकानि। एतदेव सुकरतर्कम् भगवता पाणिनेः। अतएव तत्र किञ्चित् आचार्यः सुकरतर्कं च एकशेषारम्भं मन्यते। तथा तत्र अनेक शेषारंभे तत्र तु पृथक् प्रस्थानतया गौरवं स्यात्। अतएव एकस्मिन्नेव प्रकरणे सर्वमपि एकशेष सूत्र विषयक तत्र एक शेष विधायकानि सर्वाणि सूत्राणि एकस्मिन् प्रकरणे विहितानि सन्ति। फलतः अत्र एकशेष विधाने एव लाघवं विरूप प्रतिपत्तौ गौरवम् इति वक्तुं शक्यते इति तत्र एकशेष प्रकरणारम्भात् एतस्सूच्यते। अयं विचारः सम्पन्नः। अग्रे विचारः भवति किं पुनः अयम् एक विभक्तौ एकशेषो भवति। एक विभक्तौ एकशेषः भवति इत्यस्य किं तात्पर्यम्? अत्र प्रश्नः अयं कथम् उत्थितः इत्तावत् विचारणीयः।
एक विभक्तौ यानि स्वरूपाणि एव दृष्टानि तेषाम् एक एव शिष्यते इति तु तत्र सूत्रार्थः वर्तते एव। एक विभक्त इति विषयस्य सर्वेषु विभक्तिषु यदा तत्र एकस्मिन्नपि विभक्तौ यत्र विरूपाणि न दृष्टानि स्वरूपाणि एव सर्वत्र दृष्टानि भवन्ति तेषु तत्र एकः शिष्यते अन्ये लुप्यन्ते इति नियमः। किन्तु अत्र प्रश्नः कथम् एवम् उत्थापितः भगवता भाष्यकारेण किं पुनः अयम् एक विभक्तौ एक शेषः भवति। अत्र प्रश्नः अयं भवति यतोहि एक शब्दः बहुषु अर्थेषु विद्यते। एक शब्दः संख्यावाची भवति इति तु प्रसिद्धमेव। एक शब्दः प्रधानवाची अपि भवति येषु एकः जनः। एक शब्दः समानवाची भवति एकमेव स्वरूपं भवति भोजने सर्वेषां तत्र एक शब्दः तुल्यवचनः भवति अत्र। अतः अत्र यः प्रश्नः अत्र एक शब्दः संख्यावाची इति मत्वा अत्र एक विभक्तौ इति एक शब्दः वर्तते अथवा एक शब्दः अत्र तुल्यवाची भवति। अत्र प्रश्नः उदेति यत् एक शब्दः तुल्यवाचित्वेन पाणिनिना कुत्र प्रयुक्तो वा अथवा भवदीया एषा कल्पना इत्यपि प्रश्नः भवितुमर्हति। एतस्मिन् विषये नागेशः सम्यक्तया विचारयति। सः कथयति तेनैकदिक् इतिवत् समानवाचित्वे पृथक् सर्वेभ्यः उत्पन्नायाः विभक्तेः निमित्तत्वबलात् वार्तिकोत्थानं भज्येत। एवं च एक शेष विषय स्वरूप समुदायात् एकत्व संख्या विशिष्ट विभक्तौ परतः एक शेषः इत्यर्थः किम इति प्रश्न इति भावः। अत्र भाष्य ग्रंथम तत्र अपि च भाष्य ग्रंथम अथ च प्रदीप ग्रंथम उभयोः व्याख्यानं विदधाति। यथा तेनैगदित् इति सूत्रे समानवाची भवति एक शब्दः तत्र तस्य एकवाचित्वे पृथक् सर्वेभ्यः उत्पन्नायाः विभक्ति। पृथक् अर्थात् सर्वेभ्यः यथा तत्र त्रयः रामशब्दाः वर्तन्ते इति कृत्वा रामसु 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 एवं रूपेण अथवा राम औ राम औ राम औ रामसु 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 वाक्यम् अत्र सर्वेभ्यः उत्पन्नायाः विभक्तेः निमित्तलाभात् वार्तिकोत्थानं भज्येत। अर्थात् वार्तिकस्य परिकल्पना या वर्तते सा तत्र न स्यात्। एवं च एक शेष विषय स्वरूप समुदायात् एकत्व संख्या विशिष्ट विभक्तौ परतः। एकत्व संख्या विशिष्ट विभक्तौ परतः। अथ रामश्च रामश्च अथवा रामौ रामश्च रामश्च राम इति रामाः। अतएव सर्वत्र विग्रह यथा रामौ इति विषये राम औ एवं रूपेण विग्रहः न दृश्यते। एवमेव तत्र रामः इति विषये तत्र रामजस् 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 एवं रूपेण तत्र विग्रहः न भवति अपितु एकवचनान्तमेव विग्रहः भवति। रामश्च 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 इति रामाः रामश्च रामश्च इति रामौ एवं रूपेण तत्र अतएव अत्र कथयति समुदायात् एकत्व संख्या विशिष्ट विभक्तौ परतः तत्र एकशेषः तत्रापि एवमपि वर्तते। यतोहि द्वन्द्वापवाद रूपः एकशेषः इति कृत्वा तत्र लौकिक विग्रहे अलौकिक विग्रहे यादृशं स्वरूपं द्वन्द्वे भवति तादृशमेव स्वरूपं तत्र एकशेषे भवति। यदा रामस्य लक्ष्मणस्य इति राम लक्ष्मणौ एवं रूपेण अत्र रामसु रामसु एवं रूपेण अलौकिक विग्रह रामश्च लक्ष्मणस्य इति लौकिक विग्रह भवति। तथैव रामश्च रामश्च इत्येव विग्रह भवति द्विवचन विवक्षायां बहुत विवक्षायां तो रामश्च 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 एवं रूपेण तत्र विग्रह भवति। अतएव तत्र द्वन्द्वम् अपादत्वेन प्रवाद्य एकशेषः विदिति। अयमपि विषयः अग्रे विचारितः भवेत्। अत्र केवलं तत्र
तत्स्वरूपं दर्शनाय एव अस्माभिः इत्थं प्रतिपादितम्। अत्र एतस्मिन् विषये प्रश्नः भवति। पुनः प्रश्नस्य उपरि प्रश्नः एवं भवितुमर्हति वा, अर्थात् संख्यावाचित्वेन एक शब्दस्य प्रसिद्धत्वात् अत्र एवं भवितुमर्हति, अर्थात एक ही संख्यावाची एक शब्द प्रसिद्ध है। पुनः अत्र विषयः भवति एक विभक्तौ इति चेत् न अभावात् विभक्तेः एक विभक्तौ इति कथनं भवति भवतां, तत् शोभनं न। कथं? यतोहि एक विभक्तौ परे एक शेष इत्युच्यते, तर्हि रामश्च रामश्च इति भवति। द्वितीयविवक्षायां बहुतविवक्षायां रामश्च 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 इति भवति। अत्र स्थितिः का वर्तते? यथा वाक्यस्य स्थितिर्भवति यत्र रामसु रामसु इत्यत्र यः समुदायः सः प्रत्ययान्त तदादि भिन्नः भवति। तो प्रत्ययान्त तदादि भिन्नत्वात् अत्र विभक्तौ परतः इति स्थितिर्नास्ति तस्य। कथं स्थितिर्नास्ति? भाष्यकारः कथयति अभावात् विभक्तेः, अत्र विभक्तिर्नास्ति। तदाधिकं वक्तुं शक्यते यत् रामसु रामसु यदा एवं स्थितिः वर्तते तदा रामसु इति अत्र सु इति विभक्तिः वर्तते एव। कथं भवान् कथयति यत् विभक्तेः अभावात्? तदा उच्यते न समुदायात् परा विभक्तिरस्ति। रामसु रामसु इति यः समुदायः तस्मात् समुदायात् परा विभक्तिर्नास्ति। अतः समुदायात् विभक्तिरभावात् एक विभक्तौ परतः इति नियम इति तत्र स्थितिरेव नास्ति। कथम् एक शेषः भवितुमर्हति? प्रश्नः भवति समुदायात् परा विभक्तिर्कथं नास्ति? किं कारणम्? अप्रातिपदिकत्वात्। समुदायः प्रातिपदिकः प्रातिपदिकसंज्ञकः तस्मिन् समये नास्ति इत्यर्थः। अत्र एतस्य कारणं किं वर्तते? कथम् अत्र सुत्पत्तिर्न भवति? वस्तुतः अत्र एवम् अस्ति यत् ज्ञाप् प्रातिपदिका इत्यस्य अधिकारस्य सत्त्वात् अत्र एकवचनान्तानां द्वन्द्वः क्रियते। द्वन्द्वघटकपदार्थानां सर्वत्र संख्याभेदावगमे तत्र प्रमाणं नास्ति इति कृत्वा गुणे च संख्या विवक्ष्यते। गुणे अर्थात् अप्रधाने तत्र संख्या विवक्ष्यते। यथा पशुना यजेत् इति वाक्ये तत्र एकेन पशुना इष्टं भावयेत् इत्यस्य व्याख्यानं भवति, न तु अत्र संख्या अविवक्षिता न भवति। अन्यथा बहुभिः पशुभिः यजनं भवेत्। शास्त्रं तु एकेन पशुना इष्टं भावेत् इति धिया पशुना यजेत् इति तत्र प्रतिपादितम्। एवञ्च एकैकस्मात् प्रातिपदिकात् तत्र स्वादित्पत्तिर्भवति न प्रत्येकं समुदायात्। यत्र क्वचित् गुणेऽपि संख्या न विवक्ष्यते एवं दृश्यते, प्रधानेऽपि तत्र न भवति। यथा कर्तुरी शतमं कर्म इस सूत्रेण कर्म संज्ञा भवति। तत्र एकत्व विशिष्टस्य कर्म संज्ञा भवति, द्वित्व विशिष्टस्य कर्म संज्ञा भवति, बहुत्व विशिष्टस्य कर्म संज्ञा भवति। अत्र एवं नास्ति। अत्र एकत्व विशिष्टमपि ईप्सिततमं भवितुमर्हति, द्वित्व विशिष्टमपि तत्र ईप्सिततमं भवितुमर्हति, बहुत्व विशिष्टमपि ईप्सिततमं भवितुमर्हति। फलतः यत् ईप्सिततमं तस्य कर्म संज्ञा भवति। अत्र नान्तरीयकतया संख्यायाः तत्र उपादानं
वर्तते किन्तु तत्र संख्या तथा एकत्वद्वित्व बहुत्वेन विवक्षिता न भवति। अतएव रामं पश्यति रामौ पश्यति रामान् पश्यति सर्वत्र तत्र कर्मसंज्ञा भवति, संख्यायाः तत्र प्राधान्येन अविवक्षितत्वात्। एवमेव अत्रापि गुणे अत्रापि तत्र प्राधान्येन तत्र संख्या विवक्षिता भवति। वर्तिपदं सर्वत्र संख्या भेदावगमे प्रमाणाभावात् गुणे च संख्या विवक्षते इति तत्र कैयटेन प्रतिपादितम्। अतः अत्र अप्रादि समुदायस्य अप्रादिपदिकत्वात् तत्र संख्या तत्र विभक्तिपरता नास्ति, फलतः अत्र विभक्तौ परतः एकशेषः भवति इति कथनम् उचितं न भवति। एतस्मिन् विषये भाष्यकारः पुनः अपि आक्षेपविषये कथयति, ननु च अर्थवत् प्रातिपदिकम् इति प्रातिपदिकसंज्ञा भविष्यति। यतो यः अर्थवान् भवति शब्दः तस्य प्रातिपदिकसंज्ञा भवति। अर्थवत् स्वरूपं प्रातिपदिकसंज्ञा न स्यात् इति तत्र सूत्रार्थोऽपि वर्तते। अत्र समुदायः अर्थवान् वर्तते, अतः एतस्य प्रातिपदिकसंज्ञा स्यादेव, तस्मात् विभक्त्युत्पत्तिरपि स्यात्, तस्यां विभक्तौ परतः एकशेषः स्यात् इति तात्पर्यम्। तत्र प्रश्नः भवति, कथम् अत्र समुदायस्य प्रातिपदिकत्वं वर्तते? कैयटः प्रतिपादयति, अवयवर्थातिरेकेण परस्परापेक्षायां सत्यां समुदायार्थोपजननात्। तत्र रामौ राम इत्यत्र राम राम औ इत्यत्र अथवा रामस्य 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 इति रामः इत्यत्र अवयवार्थातिरेकेण परस्परापेक्षायाम् अवयवार्थातिरेकेण अर्थात अवयवार्थद्वारा परस्परापेक्षत्वात् समुदायोऽपि अर्थवान् भवति। अतः स्वरूप समुदायाभिनिवेशिनी एका प्रातिपदिकसंज्ञा अत्र स्यात्। तत्र स्वरूप समुदायः यदा प्रातिपदिकसंज्ञा स्यात् तस्मात् स्वाद्युत्पत्तिरपि स्यात्। स्वाद्युत्पत्तौ सत्यां विभक्तौ परतः एकशेषः स्यात् इति प्रश्नः। अत्रोच्यते नियमान् न प्राप्नोति। अर्थवत् समुदायानां प्रातिपदिकसंज्ञा भवितुमर्हति, किन्तु तत्र समासग्रहणेन एतत् प्रतिपादितं, यत्र संघाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तस्य चेत् प्रातिपदिकसंज्ञा तर्हि समासस्यैव इति नियमस्य जागरूकत्वात् अर्थवत् समुदायानां समासभिन्नानाम् अत्र प्रातिपदिकसंज्ञा न स्यात् इति नियमार्थं वर्तते। यदि पुनः पृथक् सर्वेषां विभक्तिपराणाम् एकशेषः उच्यते, अत्र राम औ अथवा रामजस रामजस रामजस, तत्र एकः रामजस अथवा एकः राम औ इति शिष्यते, अन्ये लुप्यन्ते। अयं पक्षः चेत् स्यात् तर्हि का हानि? अत्र पृथक् सर्वेषां विभक्तिपराणाम् एकशेषः। इति विषये अर्थात अयं यः विचारः भवति, तत्र एक शब्दः तुल्यवाची इति मत्वा विचारः आयाति। प्रथमः विचारः एक शब्दः संख्यावाची इति मत्वा, अर्थात पृथक् सर्वेषां विभक्तिपराणाम् अर्थात समाना विभक्ति सर्वेषां स्यात्, एकैव न वा भवेत् इति मत्वा यत्र प्रश्नः भवति। अतएव भाष्यकारः कथयति, यदि पुनः पृथक् सर्वेषां विभक्तिपराणाम् एकशेषः तर्हि समाना तुल्या विभक्ति समेषां भवतु नाम। तदा उच्यते इत्थं स्वीकारे दोषः। कः दोषः? वार्तिककारः प्रतिपादयति, पृथक् सर्वेषाम् इति चेत् एकशेषे पृथक् विभक्त्युपलब्धि तदाश्रयत्वात्। अर्थात पृथक् सर्वेषां तत्र विभक्तिपराणाम् एकशेषः इति उच्यते। तदा एकशेषे सति
पृथक विभक्ति लब्धि प्राप्नोति, अर्थात पृथक पृथक्तया सर्वेभ्यः विभक्तेः प्रयोगः प्राप्नुयात्। तदा उच्यते यदा एकः एव शेषः स्यात् पृथक्तया सर्वेभ्यः विभक्त्युपलब्धि कथं भवितुमर्हति? किमुच्यते एक शेषे पृथक विभक्त्युपलब्धिरिति? एक शेष अर्थात एक शेष वेलायां पृथक विभक्त्युपलब्धि कथं? तत्र प्रयोगः निर्विभक्तिकः न भवति। यतोहि एतादृश सिद्धान्तः तत्र शास्त्रकारैः तत्र स्वीकृतः वर्तते। कः सः सिद्धान्तः? भाष्यकारः तं सिद्धान्तं स्मारयति, यावता समयः कृतः न केवला प्रकृतिः प्रयोक्तव्या न च केवलः प्रत्ययः। प्रयोगः सर्वत्र सविभक्तिकः एव भवति शब्दानाम्। अतएव अपदं न प्रयुञ्जीत इत्यपि नियमः स्वीकृतः वर्तते शास्त्रकारैः। तो अत्र तदाश्रयत्वाद् विभक्त्याश्रयत्वाद् यतस्य नियमस्य आश्रयणात् तत्र सविभक्तिकः एव निर्देशः प्राप्नुयात् विभक्तिपराणाम् एकशेषः स्यात्। यत्र हि प्रकृति निमित्ता प्रत्यय निमित्तिः तत्र अप्रत्ययिकायाः प्रकृतेः प्रयोगो भवति। एवं तत्र ये शब्दाः सन्ति तेषां स्वरूपत्रयं प्रयोग विषये दृश्यते। एकः सामान्यः प्रयोगः प्रकृति प्रत्ययान्त स्वरूपं दृश्यते, यत्र प्रकृतिरपि वर्तते प्रत्ययो हि वर्तते। यथा कारकः, कर्ता, वाचकः, अवगन्तव्यः, एवमेव तद्धितेषु औपगमः, गार्ग्यः, गार्ग्यायणः, एवं भूताः अनेके प्रयोगाः प्रकृति प्रत्यय विशिष्ट समुदाय रूपेण ते वर्तन्ते। कानिचित् एवं भूताः प्रयोगाः ये तत्र प्रकृति मात्रमेव तत्र दृश्यते, यत्र केवलं प्रकृति श्रूयते प्रत्ययः न श्रूयते। यथा अग्निचित् सोमसुत्, अग्निं चिनोति इति अग्निचित्, सोमं सुनोति इति सोमसुत्। अत्र अग्निकर्मक अग्नि उपपद चीचयने धातोः किच्छ इति सूत्रेण कुत् प्रत्यये ह्रस्वस्य प्रीति कृत तुक् इत्यनेन तुगागमे सति अग्निचित् इति शब्दः। एवमेव सोम सुनित् तत्र सोम उपपद पूर्वक शूय अभिषवे धातोः अत्र किप् प्रत्यये ह्रस्वस्य प्रीति तुगागमे सोम सुत् इति रूपं वर्तते। अत्र क्युप् प्रत्ययस्य संपूर्णस्य लोपः भवति। या शिष्यते सलुप्मानार्था विधायि इति नियमस्य सत्त्वात् अत्र अग्निचित् शब्दः सोम सुत् शब्दः तत्र प्रकृति प्रत्यय विशिष्ट समुदायस्य यः अर्थः तम् अर्थम् एते कथयन्ति, किन्तु स्वरूपं केवल प्रकृति मात्रं वर्तते। अतएव भाष्यकारः कथयति यत्र हि प्रकृति निमित्ता प्रत्यय निवृत्ति तत्र अप्रत्यायिकायाः प्रकृतेः प्रयोगो भवति। अत्र अप्रत्ययिकायाः प्रकृतेः माने प्रत्ययरहितायाः प्रकृतेः प्रयोगो भवति। तद् भवान् कथं कथयति? न केवला प्रकृतिः प्रयोक्तव्या, एवमेव यत्र प्रत्यय मात्रम् अवशिष्यते तत्र तु प्रकृतिर्नास्ति, संपूर्णस्याः प्रकृतिर्लोपः यत्र वर्तते तथापि प्रयोगः वर्तते। यथा अधुना इयान इति, अत्र केवलं प्रत्ययमात्रम् अवशिष्यते, प्रकृतिर्तत्र नास्ति, न श्रूयते। तस्याः प्रयोगः तस्य प्रत्ययमात्रस्य प्रयोगः भवति,
तर्हि भवान् कथयति न च केवलः प्रत्ययः प्रयोक्तव्यः, तत्र कथमित्थम् उच्यते? इति अत्र प्रश्नः भवति। अत्र यत् पूर्वं पृथक् सर्वेषां चेत् एकशेषे पृथक् विभक्ति उपलब्धिः प्राप्नोति इति विषये तत्र कैयटः एतस्य तात्पर्यं बोधयति। वृक्षसा इति स्थे विभक्तौ परतः यानि स्वरूपाणि तेषाम् एकशेषः उच्यमाने विभक्तिनिमित्तत्वात् प्रकृतिनिवृत्तेः केवलानां विभक्तीनां प्रयोगप्रसङ्गः इति तात्पर्यम्। अर्थात् यदा वृक्षसा इति स्थे विभक्तौ परतः यानि स्वरूपाणि तेषाम् एकः शेषः इत्युच्यते तर्हि विभक्तिनिमित्तत्वात् प्रकृतेः निवृत्तिः स्यात्, केवलानां विभक्तीनाम् एव प्रयोगः स्यात्, प्रकृतिप्रत्यय विशिष्ट समुदायस्य प्रयोगः न भवेत् इति मत्वा अत्र प्रश्नः। अत्र एतस्य भाष्य विषयस्य अग्रे विचारं विददन् भाष्यकारः कस्ति अस्तु भवतु नाम तथा। यतो हि तत्र वृक्षश्च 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 इति वर्तते। एतस्मिन् समये तत्र एकः शिष्यते, अन्ये लुप्यन्ते, तर्हि केवलं प्रकृतिमात्रस्यैव लोपः स्यात्। यतः स्वरूपाणाम् एकशेषः विभक्तौ परतः, तो विभक्तौ परतः तत्र वृक्षस्य वृक्षस्य इत्यत्र एकः वृक्षसः इति एतस्य एकशेषः स्यात्। अपरे ये वृक्षशब्दाः सन्ति वृक्षसा वृक्षसा इति, तत्र प्रकृतेर्लोपः स्यात्, तेन वृक्षसा स इति स्थितिर्भवेत्। तत्र यत्र प्रत्ययद्वयस्य स इत्यस्य श्रवणं भरतस्य किं स्यात्? तदेव भाष्यकारः कथयति। अस्तु भवतु नाम तथा। संयोगान्तलोपेन सिद्धं, तत्र स इति संयोगान्तस्य लोपः इति सूत्रेण लोपः स्यात्। अत्र विचारः भवति संयोगान्तस्य लोपः केवलं संयोगान्तस्य लोपः न विधात्, अपि तु संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इति सूत्रात्। अत्र पदत्वं कथं स्यात्? वृक्ष स इत्यत्र पदत्वं कथं स्यात्? संयोगान्तस्य पदस्य लोपः इत्युच्यते, तत्र पूर्वपदं सकारान्तं वर्तते। द्वौ सकारौ पदे इति पदत्रयं सम्पद्यते, तर्हि लोपः कथं स्यात् इत्यर्थः। संयोगान्त लोपस्य च अपवादः, संयोगादिलोपः तेन स्यात्, अर्थात् उसको संयोगाद्यरन्ते च इत्यनेन तत्र लोपः स्यात्। किं करणीयम् अत्र? अथवा हल्ग्यादिलोपः स्यात्, यतो हि तत्र द्वितीयं सकारम् आदाय हलः परः अत्र अपृक्तः हल् तृतीयः सकारः भवति। एवमेव तत्र प्रथमं सकारम् आदाय हल्त्वेन आदाय द्वितीय सकारस्य लोपः प्राप्नोति। एवं हल्ङ्याविदीर्घाश्रितम् इति सूत्रेण लोपः स्यात्। अत्र भाष्यकारः एतस्य विषये कैयटः एतस्य विषये प्रतिपादयति। संयोगस्य यः अन्तः सकारः तस्य लोपः स च हल्ङ्याभ्य इत्यनेन। संयोगस्य यः अन्तः सकारः तस्य लोपः तु भवति,
किन्तु सलोपः संयोगान्तस्य लोपः इति न भवति, अपि तु हलङ्याभ्यो दीर्घास्तृष्टम् इति सूत्रेण भवति। एवं रूपेण संयोगान्तलोपेन सिद्धम् इत्यस्य तात्पर्यम् कैयटः। एतस्मिन् विषये तत्र यद्यपि नागेशभट्टस्यापि कश्चन नूतनः विचारः वर्तते, किन्तु अस्माकं मुख्यं प्रतिपाद्यं वर्तते भाष्यग्रन्थः, तो हि तत्र किञ्चित् नूतनतया विचारः प्रदर्शितः वर्तते संयोगान्तलोप इति विषये। अत्र विचारः कः वर्तते सः तत्र कैयटः कथयति, न च तत्र सुतिसि प्रत्ययैः प्रगत्याक्षेपात् तस्यापि अप्राप्तिः। सुतिसि इत्येतत् अपृक्तं हल्लुप्यते। अलन्तात् परं दीर्घौ यौ ज्ञापौ तदन्ताच्च परं सुतिसि इत्येतत् अपृक्तं हल्लुप्यते इति एतस्य तात्पर्यं वर्तते। तत्र प्रत्ययैः प्रकृत्याक्षेपात् अत्र हलन्तात् परं सु इत्येतत् अपृक्तं हलनास्य, यतः एतस्य सूत्रस्य प्राप्तिर्न भवति। चेदुच्यते तदाक्षेपे मानाभावात् फलाभावात् तदा न तथा न भवितुमर्हति, तेन तत्र सकारस्य लोपः स्यादेव इति उच्यते। केचित् कथयन्ति यत् आष्टमिक पदद्विर्वचने भाष्यकृता वक्ष्यमाणया रीत्या पचसि पचसि इत्यादि समुदायस्य पदत्ववत् इहापि वृक्ष स इति समुदायस्य पदत्वं वृक्ष शब्दे तत्व प्रत्यभिज्ञानात् अंतसकारे सुत्वाच्च। अर्थात् स्वरूपाणामेषु विभक्तो इति सूत्रम् न केवलं तत्र अत्र वृक्षः वृक्षौ तत्र वृक्षौ वृक्षाः इति विषये प्रवर्तते, अपि च धातुविषये प्रवर्तते। यदा अत्र पचति तत्र पचतः पचति इति भवति। पचतः इत्यत्र पचति पचति इति प्राप्तं द्वित्वविवक्षां पचति, तत्र एकशेषः भवति। एकशेषे सति तत्र पच धातुः अत्र द्वित्वविवक्षायां प्रथमद्विवचने तत्र तस् प्रत्यये शवाधिकारे सति पचतः इति रूपं निष्पद्यते। तत्रापि एतस्य प्रयोग अग्रे अत्र भूयान् विचारः एतस्मिन् सूत्रे वर्तते, तत्रैव एतस्मिन् विषये विचारः भविष्यति। एवं यथा तत्र पचसि पचसि इति समुदायस्य पदत्वविधानं भवति, अत्रापि वृक्ष स इत्यत्र समुदायस्य पदत्वमादाय वृक्ष शब्दे तत्र तत्व प्रतिभिज्ञानात् अंतसकारे सुत्वाच्च तत्र तथा प्रयोगः कर्तुं शक्यते। यद्यपि ईदृशविषये संयोगादिलोप संयोगान्तलोपयोः तत्र अविशेषः उक्तः, अर्थात् उभयोर्लोपः भवितुमर्हति, किन्तु भाष्ये तत्र संयोगान्तलोपः उक्तः वर्तते। संयोगान्तलोपेन सिद्धः संयोगान्तलोपस्यैव सिद्धिर्भवति। हलङ्यादिलोपः तत्र हलन्त प्रकृतेः परत्वात् भवति, तदर्थमत्र तस्य ज्ञानं न करणीयम् इति भाष्यदृष्ट्या तत् संयोगान्तस्य लोपः एतनेन सूत्रेण तत्र लोपस्य प्रवृत्तिर्भवति। एवं तत्र संसाधितं नागेशभट्टेन। भाष्ये अग्रे उच्यते यत् भाष्ये पूर्वं संयोगान्तलोपेन सिद्धम् इति कथितं वर्तते, तत्रैव अग्रे कुतो नु खल्वेतत् परयोः वृक्षशब्दयोः निवृत्तिर्भविष्यति न पुनः पूर्वयोरिति। अत्र स्वरूपाणाम् एकशेषः भवति। एवं यानि स्वरूपाणि दृष्टानि तेषाम् एकशेषः भवति। कस्य एकशेषः भवति, कस्य च लोपः भवति इति विषये कश्चन
निर्देशः सूत्रकारेण नैव दर्शितः। तत्र कश्चन नियमः प्रथमस्य त्यागे मानाभावात् इति प्रथमः शिष्यते, अपरस्य अपरयोर्वा लोपो भवति इति धिया अत्र भाष्यकारः अत्र कथयति। कुतो नु खल्व एतत् परयोः वृक्षशब्दयोर्निवृत्तिः। अत्र बहुत विवक्षायां परयोः इत्युक्तं वर्तते। यत्र द्वितीयविवक्षां तत्र परस्य इति कथनीयं वर्तते। तो परयोः वृक्षशब्दयोः निवृत्तिर्भवति भविष्यति, न पुनः पूर्वयोः। पूर्वयोः निवृत्तिर् स्यात्, सर्वथा परस्य तत्र एकशेषः स्यात् इति कथं न इति प्रश्नः। एतस्मिन् विषये भाष्यकारः समाधाति। तत्र एतत् स्यात् पूर्ववृत्तौ अपि सत्यां संयोगादिलोपेन सिद्धम्। अर्थात् पूर्वनिवृत्तौ यत् सत्यामपि तत्र संयोगादिलोपेनैव सिद्धं भवति। अत्रापि एकस्य पदस्य संयोगादिर्नास्ति इति हलङ्ग्यादिलोपमेव संयोगादिलोपं प्रतिपन्नः। संयोगश्चासौ प्रत्येकं हलां संयोग संज्ञा पक्षाश्रये आदिश्च वृक्षशब्दापेक्षया तस्य लोपः हलङ्ग्यादि लोपेन अर्थात् हलङ्ग्यादि लोपस्य इति मत्वा अत्र प्रश्नः। अत्र एतस्मिन् विषये पुनः शंका भवति। न सिद्ध्यति तत्र अवरतः द्वयोः सकारयोः श्रवणं प्रसज्येत्। अत्र अवरतः द्वयोः सकारयोः श्रवणं प्रसज्येत्, तत्र तेषां लोपः न भवितुमर्हति। तत्र पुनः तत्र पूर्वोक्तं स्मारयति भाष्यकारः। यत्र च संयोगान्तलोपः नास्ति तत्र च न सिद्ध्यति। अर्थात् यत्र संयोगान्तलोपः न भवति तत्र तु अन्यथा न भवितुमर्हति। क्व च संयोगान्तलोपः नास्ति? द्विवचन बहुवचनयोः। यत्र द्विवचनस्य प्रयोगः वर्तते बहुवचनस्य प्रयोगः वर्तते तत्र कथं तत्र संयोगान्तलोपः प्राप्नुयात्? अत्र एतस्य तात्पर्यं किमस्ति? क्व च संयोगान्तलोपो नास्ति द्विवचन बहुवचन शब्दयोः द्विवचन बहुवचनयोः। एतस्य किं तात्पर्यम्? एतस्य तात्पर्यं कैयटः प्रतिपादयति। ये स्वभावादेव द्विवचन बहुवचनान्ताः प्रयुज्यन्ते तेषु तथा न भवितुमर्हति। एवं भूता शब्दाः के सन्ति यथा द्विवचनस्य प्रयोगः भवति। गोदा शब्दः वर्तते। गोदौ इति सर्वत्र द्विवचनान्तम् एव एतत् पदं भवति। एवं दाराः, दारा शब्दः नित्य पुल्लिंगा बहुवचनान्तः। तत्र एकशेष विवक्षायां तत्र दाराजस् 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 इत्येव स्यात्। गोदो इत्यत्र गोदा औ गोदा औ गोदा गोदा औ गोदा औ इति भवेत्। एवं सिकता शब्दोऽपि बहुवचनान्तः, अपशब्दोऽपि बहुवचनान्तः। सिकताश्च सिकताश्च, सिकताजस् सिकताजस् सिकताजस्। एषु स्थलेषु संयोगान्तलोपस्य प्राप्तिर्न भवितुमर्हति। तर्हि कथं तत्र भवान् कथयति संयोगान्तलोपेन सिद्ध्यति? अत्र द्विवचन बहुवचन परेषु परतः एकशेषे सति द्विबहुवचनानां श्रवणप्रसङ्गः स्यात्। यदा एकशेषाकृतैकशेषाणां पुनः एकशेषे क्रियमाणे द्विवचन बहुवचन श्रवण प्रसंगः स्यात् तस्य तत्र कथम् अत्र विचारः भवितुमर्हेत् इति धिया अयं प्रश्नः उत्थापितः। संयोगान्त तत्र यत्र च संयोगान्तलोपो नास्ति तत्र च न सिद्ध्यति। एतस्य समाधानं भाष्यकारः कथयति। यदि पुनः समासः एकशेषः उच्यते, अत्र असमस्तानाम् एकशेषः नास्ति। समस्तानाम् तत्र समस्ताः यदा भवन्ति तदा एकशेषः। यथा रामश्च रामश्च
अत्र इतरेतरद्वन्द्वः भवति। प्रातिपदिक संज्ञायां सुबुलुकी सति राम राम इत्यवस्थायाम् एकशेषः भवति, तेन रामौ द्वितीयविवक्षां रामौ इति भवति। एवमेव बहुत्वविवक्षां रामस्य रामस्य रामश्च एक तत्र द्वन्द्वः भवति, इतरेतरद्वन्द्वः, अनन्तरम् एकशेषः भवति। बहुत्वविवक्षां बहुवचने सति रामाः इति भवति। एवम् अत्र सिकताः सिकताः सिकताश्च, अत्र सिकताजस् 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 एकशेष तत्र नारायण तत्र द्वन्द्वसमासः, अनन्तरम् एकशेषः। बहुत्वविवक्षां तत्र जस् विभक्तौ सत्यां सिकताः इति भवति। एवं दाराः, एवं तत्र बोधौ इत्यपि सः फलतः दोषः न भवति। एवं यदि पुनः समासे एकशेषः उच्यते तदा न दोषः इति समाधानस्य स्वरूपं वर्तते। अत्र प्रश्नः भवति किं कृतं भवति, अर्थात् अनेन किं स्यात्? समासे एकशेषः भवतु अथवा विग्रहावस्थायाम् एकशेषः भवतु समासं प्रबाध्य, अत्र विशेषः कः? भाष्यकारः कथयति कश्चित् वचनलोपः परिहृतो भवति। कश्चित् वचनलोपः अर्थात् यः शब्दः नित्यं द्विवचनान्तः नित्यं बहुवचनान्तः, तत्र तेषां विभक्तीनां लोपे कृते सति तत्र एकशेषः सम्यक्तया भवति, कश्चन दोषः न आयाति। एवं रीत्या अत्र दोषः तत्र वचनलोपः परिहृतो भवति। तत्र प्रश्नः भवति तर्हि स्वरूपाणाम् एकशेष एक विभक्तौ इत्यत्र स्वरूपाणां समासे एकशेषः एक विभक्तौ इति सूत्रस्वरूपं भवेत्। स्वरूपाणां समास एकशेष एक विभक्तौ इति सूत्रस्वरूपं। समासग्रहणं तत्र करणीयं भवेत् इति मत्वा प्रश्नः भवति तत्तर्हि समासग्रहणं कर्तव्यम्। अत्र सूत्रे समासग्रहणं करणीयम्, अन्यथा यदा समास शब्दः तत्र उपदिष्टः न भवेत्, उच्चरितः शब्दः प्रत्यायको भवति नानुच्चरितः, फलतः एतस्य सूत्रस्य व्याख्याने एक विभक्तौ यानि स्वरूपाण्येव दृष्टानि तेषां समासे एकशेषः भवति। एवं तत्र सूत्रार्थः कथं भवितुमर्हति समासशब्दप्रयोगं विना इति प्रश्नः। एतस्य समाधानं विषये चिन्तनं कुर्वन् भाष्यकारः कथयति तत्र हि समासग्रहणं कर्तव्यम्, उच्यते न कर्तव्यम्, प्रकृतम् अनुवर्तते, अर्थात् एतस्मिन् सूत्रे तस्य अनुवृत्तिर्भवति। क्व प्रकृतम् अनुवर्तते, क्व प्रकृतम्? तिष्य पुनर्वसोर्नक्षत्रद्वन्द्वे समा बहुवचनस्य द्विवचनं नित्यम्। अत्र तिष्य पुनर्वसो वसोर्नक्षत्रद्वन्द्वे इत्यत्र द्वन्द्वपदं वर्तते, द्वन्द्वे इति। तत्र द्वन्द्वे इति पदस्य अत्र अनुवृत्तिः स्यात्। अत्र प्रश्नः भवितुमर्हति, यतोहि नक्षत्रद्वन्द्वे इति शब्दः पठितः तत्र वर्तते। अत्र एक योग दृष्टानां सहैव प्रवृत्ति सहैव निवृत्ति इति रीत्या अत्र नक्षत्रद्वन्द्वे इति समुदायस्य तत्र अनुवृत्तिः स्यात्, न तु तद्घटकस्य द्वन्द्वे इत्यस्य। तथा कथं तत्र समासस्य अनुवृत्तिर्भवति भवान् ब्रवीति इति कश्चन प्रश्नः अत्र भवितुमर्हति। तस्य समाधानं वर्तते क्वचिदेकदेशोऽप्यनुवर्तते इति। क्वचित् इष्टस्थले एकदेशोऽपि अनुवर्तते, अत्र एकदेशस्य द्वन्द्वे इति भागस्य तत्र अनुवृत्तिः भवितुमर्हति, फलतः न कश्चन दोषः इति समाधानं भवितुमर्हति। एतस्मिन् विषये अत्र प्रश्नः भवति समास इच्छेत् स्वर समासान्तेषु दोषः।
केवलं समाद्वन्द्वे इति समासस्य अनुवृत्तौ सत्यामेव दोषाणां शान्तिर्न भवितुमर्हति। अपरे च नूतनाः दोषाः तत्र भवेयुः। के च ते दोषाः? यत्र समासः भवति तत्र कश्चन समासान्त प्रत्ययोऽपि भवति, तस्य प्रसङ्गस्य। अपि च समस्तस्य शब्दस्य कश्चन स्वर विशेषः भवति। यथा समासस्य इति सूत्रेण समासान्तोदात्तता भवति। यत्र च बहुव्रीहि समासः तत्र पूर्वप्रकृतिस्वरः भवति। क्वचित् तत्पुरुषे पूर्वप्रकृतिस्वरः भवति। क्वचित् समासे पूर्वपदस्य अन्तोदात्तता भवति, आद्युदात्तता भवति। क्वचित् समासे उत्तरपदस्य अन्तोदात्तता आद्युदात्तता वा भवति। तो एतेषां स्वराणां तत्र प्रवृत्तिः स्यात्, समासान्तस्य च प्रवृत्तिः स्यात्, तर्हि समाद्वन्द्वे इत्यनुवृत्त्यापि अनेके दोषाः अत्र भवेयुः। तेषां समाधानं किं स्यात्? समासित चेत् स्वर समासान्तेषु दोषः, समासित चेत् स्वर समान्तेषु दोषः स्यात्। स्वरः कुत्र? यथा अश्वश्च अश्वश्च इति अश्व, अश्व शब्द यथा पूर्वमस्माभिः उक्तम्, अत्र आद्युदात्तः वर्तते। यदा अश्वस्य अश्वश्च इत्यत्र एक शेषः भवति, तत्र उभयोः अश्वशब्दयोः यः उदात्तस्वरः सः उदात्तस्वरः एकस्मिन् शिष्टे तत्र अश्वे तत्र प्राप्नोति। तर्हि अत्र उदात्तद्वयं स्यात्। अथ च अत्र अश्वशब्दः यः अश्वौ यः शब्दः वर्तते, अत्र समासान्तमद समासस्य इति सूत्रेण अन्तोदात्तता स्यात्। तो अश्वौ इत्यत्र औ उदात्तः स्यात्। यतोहि अश्व अत्र वकार घटकः हकारः समासान्तत्वात् अन्तोदात्तः स्यात्। अनन्तरं तत्र औ विभक्तिः। यदा अत्र एकदेशः भवति ते एकादेश उदात्तेन उदात्तः इति सूत्रेण औ शब्दः एकादेशरूपः सोऽपि उदात्तः स्यात्। अपरः अकार घटकः तत्र अश्व इत्यत्र अकार घटकः यः तत्र स्वरः सः अनुदात्तः स्यात् शिष्टस्वरत्वेन। इयं तत्र स्थितिर्भवेत्। इष्यते अश्वशब्दः अद्युदात्तः भवेत् नित्वात्, नित्यादिनित्यं सूत्रेण अद्युदात्तता भवति, किन्तु अन्तोदात्तता स्यात्। समासान्तोदात्तत्वे कृते एकशेषः प्राप्नोति। अत्र इदम् इह सम्प्रदार्यं समासान्तोदात्तं क्रियताम् एकशेषः इति किमत्र कर्तव्यम्? एतस्य तात्पर्यं किम् अस्ति? अर्थात् पूर्वं समासं विधाय समस्तस्य शब्दस्य तत्र एकशेषः क्रियते, अनन्तरं तत्र समासस्य सूत्रेण तत्र अन्तोदात्तता क्रियते इति भवतः कृते उचितं वर्तते, अथवा तत्र अश्वस्य इत्यवस्थायामेव प्राप्तं द्वन्द्वम् अपवादत्वेन प्रबाध्य तत्र एकास्य एकशेषः क्रियते, तेन तस्य शब्दस्य यः मुख्यः स्वरः स भवेत् इति वा कः पक्षः अत्र भवतः स्वीकृतः भवति? उच्यते परत्वात् समासान्तोदात्तत्वं परत्वात् समासान्तोदात्तं करणीयम्। तदा भवति समासान्तोदात्ते दोषो भवति। एवमेव स्वरदोषः। एवञ्च समासान्त प्रत्यय विषयेपि दोषः। यथा रिच् रिच् ऋक् शब्दः, ऋक् ऋचौ ऋचः इति शब्दः। अत्र रिच् शब्दः यदा द्वित्वविवक्षा भवति ऋक्ष ऋक्ष, तदा एकशेषस्य ऋचौ इति रूपं निष्पद्यते। अत्र ऋक्ष ऋक्ष इत्यवस्थायां पूर्वं द्वन्द्वसमासं विधाय अनन्तरं तत्र द्वित्वविवक्षाम् अविकृत्य ऋच औ इत्यवस्थायाम् अत्र ऋक्पूर्वधूपथा मानक्षे अनेन सूत्रेण समासान्त अप्रत्ययः स्यात्, तेन ऋच इति शब्दः भवेत्। तर्हि अत्र दोषः समासान्ते कृते अथवा अथ च यदा समासान्त प्रत्ययः स्यात् तदा असारूप्यं स्यात्। असारूप्यं स्यात् यतोहि असारूप्ये सति तत्र एकशेषः न प्राप्नोति। कथम् असारूप्यं? प्रथम ऋच शब्दः
चान्तः द्वितीयः अकारान्तः वैरूप्यात् अत्र एक शेषोऽपि न भवति। तत्र प्रश्नः भवति इदम् इह सम्प्रदार्यं समासान्तः क्रियताम् एक शेषः किमत्र कर्तव्यम्? परत्वात् तत्र समासान्तः एव स्यात्। फलतः समासान्तेऽपि समासान्ते च दोषो भवति। एवं रीत्या समासे सति तत्र स्वरस्य दोषः प्राप्नोति, समासान्त प्रत्ययस्य दोषः प्राप्नोति। फलतः एतस्य समाधानं विधायैव अग्रे विचारः भवितुमर्हति। यतो हि समयः सञ्जातः, अतः अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।